ನೀವು ಕಷ್ಟಗಳಿಂದ ಬಳಲುತ್ತಿದ್ದರೆ ನಿಮ್ಮ ಕಷ್ಟಗಳನ್ನು ಗುರುರಾಯರು ಪರಿಹರಿಸಬೇಕು ಎಂದರೆ ಈ ಒಂದು ಮಂತ್ರವನ್ನು ಪಠಿಸಿ ರಾಯರೇ ಬಂದು ನಿಮ್ಮ ಎಲ್ಲ ಕಷ್ಟಗಳಿಗೆ ಪರಿಹಾರ ನೀಡುತ್ತಾರೆ नानाशाय वेद नानापूर्णाय नमस्ते गुरो श्रीराघवेन्द्रार्य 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 पाहि प्रभो श्रीराघवेन्द्रार्य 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 पाहि प्रभु नानाशाय वे नानापूर्णाय नानादात्रे नमस्ते गुरु श्रीराघवेन्द्रार्य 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 श्री पाहि प्रभु घवेन्द्रार्य श्रीराघवेन्द्रार्य श्रीराघवेन्द्रार्य पाहि प्रभु अग्नाशाय विज्ञानापूर्णाय सुज्ञानादात्रे नमस्ते गुरो श्रीराघवेन्द्रार्य श्रीराघवे ी राघवेन्द्राय पाहि प्रभो श्रीराघवेन्द्रय श्रीराघवेन्द्रा श्रीराघवेन्द्रार्य पाहि प्रभो अग्नशाय विज्ञान पूर्णाय सुज्ञाने नमस्ते गुरु oh नमस्ते गुरो श्रीराघवेन्द्रार्य श्रीराघवेन्द्र राघवेन्द्रय श्रीरा श्रीराघवेन्द्रय श्रीराघवेन्द्रय पाहिन्दु अज्ञानानशाय विज्ञानपूर्णाय सुज्ञानादात्रे नमस्ते गुरु श्रीराघवेन्द्राय श्रीरा नमस्ते गुरो श्री श्रीराघवेन्द्रार्याघवेन्द्रारि पाहि प्रभो श्रीराघवेन्द्राय श्री श्रीराघवेन्द्रा ನೀವು ಕಷ್ಟಗಳಿಂದ ಬಳಲುತ್ತಿದ್ದರೆ ನಿಮ್ಮ ಕಷ್ಟಗಳನ್ನು ಗುರುರಾಯರು ಪರಿಹರಿಸಬೇಕು ಎಂದರೆ ಈ ಒಂದು ಮಂತ್ರವನ್ನು ಪಠಿಸಿ ರಾಯರೇ ಬಂದು ನಿಮ್ಮ ಎಲ್ಲ ಕಷ್ಟಗಳಿಗೆ ಪರಿಹಾರ ನೀಡುತ್ತಾರೆ नमस्ते गुरु श्रीराघवेन्द्राय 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 पाहि प्रभो श्रीराघवेन्द्राय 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 पाहि प्रभु नानाशाय वे नानापूर्णाय सु नानादात्रे नमस्ते गुरु श्रीराघवेन्द्रार्य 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 पाहि प्रभु श्रीराघवेन्द्रार्य श्रीराघवेन्द्र ी पाहि प्रभु अज्ञानानाशाय विज्ञानापूर्णाय सुज्ञानादात्रे नमस्ते गुरो श्रीराघवेन्द्राय श्रीराघवेन्द्राय श्रीरा श्रीराघवेन्द्राय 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 पाई प्रभो अग्नशाय विज्ञानपूर्णाय सुज्ञाने नमस्ते गुरो श्रीरा या वे नानापूर्णाय सु नानादात्रे नमस्ते गुरो श्रीराघवेन्द्रार्या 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 पिन्द्र श्रीराघवेन्द्रार्या श्रीराघवेन्द्र ग्नानशाय विज्ञानापूर्णाय सुज्ञाना दात्रे नमस्ते गुरु श्रीराधवेन्द्रार्य श्रीरा नानादात्रे नमस्ते गुरो श्रीराघवेन्द्रार श्रीराघवेन्द्रार श्रीराघवेन्द्रारि पान्द प्रभु श्रीराघवेन्द्रार श्री श्रीराघवेन्द्रा ನೀವು ಕಷ್ಟಗಳಿಂದ ಬಳಲುತ್ತಿದ್ದರೆ ನಿಮ್ಮ ಕಷ್ಟಗಳನ್ನು ಗುರುರಾಯರು ಪರಿಹರಿಸಬೇಕು ಎಂದರೆ ಈ ಒಂದು ಮಂತ್ರವನ್ನು ಪಠಿಸಿ ರಾಯರೇ ಬಂದು ನಿಮ್ಮ ಎಲ್ಲ ಕಷ್ಟಗಳಿಗೆ ಪರಿಹಾರ ನೀಡುತ್ತಾರೆ स्ते गुरु श्रीराघवेन्द्रार्य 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 पाहि प्रभु श्रीराघवेन्द्रार्य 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 पाहि प्रभु प्रभुज्ञानाशाय नानापूर्णाय सु नमस्ते गुरु श्रीराघवेन्द्रार्य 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 पाहि प्रभु श्रीराघवेन्द्रार्य श्रीराघवेन्द्रार्य श्रीराघवेन्द्र ज्ञानानाशाय विज्ञानापूर्णाय सुज्ञानादात्रे नमस्ते गुरु श्रीराघवेन्द्राय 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 पाहि प्रभो श्रीराघवेन्द्राय श्रीरा

नमस्ते गुरु श्रीराघवेन्द्र्य श्री ज्ञाननशाय विज्ञानपूर्णाय सुज्ञानदात्रे नमस्ते गुरु श्रीरागवेन्द्राय श्रीरा नमस्ते गुरो श्रीराघवेन्द्रा